कर्मानुबन्धेन मनुष्यलोके न रूपमस्य ततोपलभ्यते नान्तो न चान्देन तथां प्रतिष्ठा आसोतमेन सुविरूढमूलां मासाङ्गशास्त्रेण दृढेन चित्वा ततः पदं सारपरिमार्गिताभ्यां यस्मिन् गतानानि वतान्ति भूया त्वमेव चाद्यां पुरुषां प्रपद्ये यतः प्रवृत्तिरसिता पुराणे निर्माणमोहाजितसङ्गदोषा आध्यात्मनित्या विनिवेदकामा द्वन्द्वैर्विमुक्ता सुखदुःखसङ्गै गच्छन्तमूढा पदमावयं तत् न तद्वासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते त्वधाम परमं मम ममैवं जीवलोके जीवभूता सनातन मनःषष्ठानीन्द्रियाणि प्रतिष्ठानि कर्षति शरीरं यकोवाप्नोति यच्चाप्युक्ता मतेश्वर गृहे त्वेतानि संयाति वायुर्गन्धानि वासय शूद्रं च स्पर्शनं च रसनं घ्राणमेव च आदेशाय वनचाय विषयानुपसेवते उत्तमादिकृतं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषा यदन्तो योगिनः चैनं पश्यन्तं मन्दमस्थितं यदन्तो व्याकृतर्माणो नैनं पश्यन्ति चेतसा यदादित्यगतं तेजो जगदभासयते किं मत्स्यन्तमस्याचाप्नो दत्तजो विधिमामकः कामाविश्यस्य भूतानि वायुरम्यदेहमाश्रितं प्राणापानसमायुक्ता वचनं च दुर्वितं सर्वसितां दिवसन्निविष्टो मातास्मि दीर्घानभुवनं च वेदैः सर्वे मा वेदो वेदान्तविद्वेन स्वामितो पुरुषो लोके सरसचर एव सर्वाणि भूतानि कुतस्तुच्चर उच्यते उत्तमः पुरुषस्यन्य परमात्मैनो भारत यो लोकात्रयमां विश्वा निवर्तामहेश्वर यस्मात् चरमतीतोः पञ्चरसंविदोत्तमः अतोऽस्मि लोके वेदे स प्रसिद्धः पुरुषोत्तमः यो मामेव सम्मूढो जानाति पुरुषोत्तमः अजस्रं सर्वभावेन भारत इति द्वैतमं च संविदमुक्ता मया नद एतद्बुद्ध्य बुद्धिमं च कितिकित्यस्य भारत ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै अन्नपूर्णे सदा पूर्णे शङ्कराग्राणवल्लभी ज्ञानावैराग्यसीतां भिक्षं देहि च पार्वती माता च पार्वती देवी पिता देवो महेश्वर बान्धवा सर्वे सुदेशो भुवनात्रय गोवीयं सुगोविन्द ममेव समर्पितं ध्यानात् सुगोभुक्ता प्रसीदा परमेश्वर हरि ओं ब्रह्म परं ब्रह्म हरे ब्रह्म कतो ब्रह्मभूतं ब्रह्म एकतेन गन्तव्यम् अर्मकर्मणा हरि ओं तत्सत् अन्नं ब्रह्म रसो विष्णु उक्ता देवो महेश्वर एवं युक्तानि यो मुक्ते सर्वदेशेन युज्यते ॐ नमः पार्वतीपतये हर महादेव शम्भो